अचिन्त्य व्यक्त रूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरण कमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः। श्री राम जय राम जय जय राम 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 श्री राम जय राम जय जय राम। अयि भो मित्राणि, अस्माकं चर्चा यत्र चलति तत्र तुरीयसिद्धान्तस्य स्पष्टाधिकारे यत्र अस्माकं चर्चा ह्यस्तन दिने प्रचलति साम्प्रतं वर्तते तत् भुजज्यायाः कोटिज्याः साधन विषये भुजज्यायाः साधनं कथं भवेत् कोटिज्यायाः साधनं कथं भवेत् इत्यस्मिन् विषये किञ्चित् अस्माभिः ह्यस्तन दिने तदा अत्र पुनः ततः किञ्चित् अग्रे चलामः किञ्चित् उक्त्वा तस्मिन् विषये पुनः चलामः। अत्र किं महत्त्वपूर्णं वर्तते अत्र महत्त्वपूर्णं वर्तते यत् तुरीयसिद्धान्ते ये केऽपि विषयाः ते तेषु महत्त्वपूर्णविषये भुजज्य कोटिज्याः साधनं भुजज्या भुजज्या कोटिज्यायाः भुजज्यायाः साधनाय अत्र सर्वादौ भुजज्यायाः कोटिज्यायाः ज्ञानाय तस्य चत्वारः पादाः क्रियन्ते। चतुर्षु पादेषु क्रमशः प्रथमे द्वितीये तृतीये चतुर्थे च पादे कथं भुजांशानां कथं कोट्यंशानां ज्ञानं भवति भुजांशानां ज्या भुजज्या कोट्यंशानां ज्या कोटिज्या गोज्या वा भवितुम् अर्हति। तर्हि प्रथमे पादे इत्यस्य अभिप्रायः के इत्यस्य अभिप्रायं वर्तते यदा यदा मध्यमग्रह उच्चात् अग्रिम त्रिषु राशिषु भवेत् यदि मंदोच्चात् अग्रिम त्रिषु राशिषु यदि मध्यम ग्रह भवेत् तदा किमस्ति किमस्ति मध्यम ग्रह
उच्चात् अग्रिम त्रिराशिषु अभ्यन्तरे अस्ति तदा प्रथमे पादे मध्यम ग्रह। यदि मंदोच्चात् त्रिराशितः अधिकं षड्राशितः न्यूनं यदि मध्यम ग्रह स्यात् तदा द्वितीय पादे मध्यम ग्रह। पुनः एक बार मंदोच्चात् त्रिराशितः अधिकः षड्राशितः न्यूनं यदि मध्यम ग्रह स्यात् तदा द्वितीय पादे तस्य स्थितिः वर्तते। एवमेव षड्राशितः मंदोच्चात् षड्राशितः अधिकः नवराशितः न्यूनं यदि मध्यम ग्रह स्यात् तदा तृतीये पादे। एवमेव मंदोच्चात् नवराशितः अधिकः यदि मध्यम ग्रह स्यात् तदा चतुर्थे पादे च मध्यम ग्रहस्य स्थितिः भवति। मध्यम ग्रहस्य स्थितिम् अवलोक्य प्रथम पादे एतस्य मध्यम ग्रहस्य स्थितिः वा द्वितीय पादस्य वा तृतीय वा चतुर्थ पादस्य सर्वादौ मध्यम ग्रहस्य स्थितिः कस्मिन् पादे अस्ति तस्य ज्ञानं भवेत्। तेन किं ज्ञायते? तेन भुजांशानां कोट्यंशानां ज्ञानं भवितुमर्हति। अत्र पदद्वयं सामान्यतया अत्र प्रयुज्यते, गतांशाः गम्यांशाः। गतांशाः के ये व्यतीताः अंशाः गतांशाः भवन्ति। ये गताः अंशाः व्यतीताः अंशाः भवन्ति ते गतांशाः। ये भोक्तुं योग्याः अंशाः सन्ति ते भोग्यांशाः। गम्यांशाः भोग्यांशाः वा। गम्यांशाः भोग्यांशाः अपि भवितुमर्हन्ति मित्राः। कदाचित् अत्र शब्दः तस्य कृते न उपदिष्टः, परन्तु ये गम्यांशाः भवन्ति ते भोग्यांशाः भवन्ति। अत्र पश्यन्तु एकवारं। यदि मध्यम ग्रह प्रथम पादे अस्ति तस्य ज्ञानं कथं भवेत्? मंदोच्चात् ग्रह विशोधनीयम्, मध्यम ग्रह विशोधनीयम्। मध्यम ग्रह में से भाई मध्यम ग्रह को मंदोच्च में से घटा दिया, घटाने पर जो आया यदि यदशेषः लभ्यते यदि तर्शेषं त्रिराशितः न्यूनं स्यात्, त्रिराशितः न्यूनं स्यात् तदा प्रथमे पादे तस्य स्थितिः इति उद्घोष्यते। यावद् केन्द्रं भवति, केन्द्रं नाम मंदोच्चात् ग्रहं विशोध्य केन्द्रं भवति। मंदोच्चात् ग्रहं विशोधनेन मंद केन्द्रम्। यदि शीघ्रोच्चात् मध्यम ग्रह विशोध्यते चेत् तदा शीघ्र केन्द्रं तस्य इति हरिसन्धिने अपि अस्माभिः स्वीकृतमेव। अत्र केन्द्रं यदि प्रथमे पादे अस्ति यावत् अंशाः गतांशाः भवन्ति, अर्थात उच्चात् मध्यम ग्रह यावत् अंशाः भवन्ति तावदेव अंशाः भवन्ति। अत्र भुजांशाः गतांशाः। प्रथमे पादे गतांशाः एव भुजांशाः। ध्यानेन पश्यन्तु मित्राणि, यतोहि यदि कन्फ्यूजन अस्ति तदा केचन वदन्ति कन्फ्यूजन अस्ति तदा एषः दोषः, परन्तु मया तथा न चिन्त्यते। कंफ्यूजन इज अ बिगिनिंग स्टेज ऑफ द लर्निंग। जब हम कुछ जानने की इच्छा करते हैं तब कंफ्यूजन होता है। जानने की इच्छा कर रहे हैं और समझ में नहीं आ रहा। यदि हम कुछ जानना ही नहीं चाह रहे तो कंफ्यूजन नहीं होगा। या हम बहुत कुछ जान गए, गुरुजी कहते हैं, जिसको प्रोफेसर सर्व नारायण झा जी जो केंद्रीय संस्कृत विश्वविद्यालय लखनऊ परिषदस्य एते आचार्याः तत्र निदेशकत्वेन तत्र वर्तन्ते। ते कुलपतयः अपि कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य कुलपतयः अपि आसन्। ते प्रायः वदन्ति ये किञ्चित् किञ्चित् जानाति तेषां कृते ब्रह्मा अपि किमपि कर्तुं न शक्नुवन्ति। अतः किञ्चित् किञ्चित् ज्ञानं न भवेत्। अज्ञानं भवतु वा ज्ञानं भवतु, एकस्मिन् स्थाने भवतः स्थितिः भवेत्। एतस्य विषयस्य ज्ञानम् अस्ति नास्ति इति वक्तव्यम्।
यदि नास्ति तदा ज्ञातव्यम, यदि अस्ति तत्तु समीचीनमेव। अतः किंचित किंचित यह जानाति तेषां कृते ब्रह्मापि किमपि कर्तुं न शक्नुवन्ति। अतः कन्फ्यूजन यत्र अस्ति तत्र स्पष्टं ज्ञानं क्रियते। यद पहली चीज अर्हता आ गई हमारे अंदर, कन्फ्यूजन हो गया, इसका मतलब हम सीखना चाह रहे हैं। कन्फ्यूजन होगा ही तब जाते या सीखना चाहते हैं। सीखना चाहते हैं, समझ में आ रहा है तो कन्फ्यूजन होगा ही नहीं। नहीं समझ में आ रहा, इसका मतलब हमारा अज्ञान लड़ रहा है उस ज्ञान से। उस ज्ञान मार्ग पे जाने के लिए जो बाधा है, वह बाधा हमको परेशान कर रही है, लेकिन हम आगे बढ़ रहे हैं। अज्ञान ज्ञान का संग्राम है, कन्फ्यूजन। अत्र किमस्ति, यदि केंद्रम, केंद्रम नाम उच्चात ग्रहम विशोध्य, उच्चात्ग्रहम् उच्चात ग्रहम उच्चकेन्द्रम् विशोध्य केंद्रम। उच्चकेन्द्रम् केंद्रम यदा भवति, यदि केंद्रम प्रथमे पादे केंद्रम स्यात्, प्रथमे पादे केंद्रम स्यात्, तदा किमस्ति, तदा ये अंशाः केंद्रस्य, ये केंद्रस्य अंशाः ते एव गतांशाः भुजांशाः भवन्ति। तेषां ज्या ज्ञातव्या। यथा परमापकर्मज्ञा अस्माभिः साधिता, परम क्रांति चतुर्विंशति अंशात्मकं भवति, तस्य ज्या अस्माभिः साधिता। एवमेव प्रकारेण अत्रापि एतेषां भुजांशानाम्, एतेषां गतांशानाम्, एतेषां केन्द्रांशानां ज्या अत्र ज्ञातव्या। केंद्रस्य ये अंशाः गतांशाः भवन्ति। जो अंश भाई केंद्र के आए, कैसे केंद्र के आए? हमने उच्च में से मध्य मध्य मध्यम ग्रह मंदोच्च मंदोच्च में से मध्यम ग्रह को घटा दिया। घटा घटाने पर मंद केंद्र हुआ। मंद केंद्र के जो राशि अंश कला विकला हुए, वही गतांश है, वही भुजांश है प्रथम पाद में। अब उनको तीन राशि में से घटा दीजिए। ये गतांशा भवन्ति प्रथमे पादे, तान अंशान, तान भुक्तांशान, तान गतांशान, तान केंद्रांशान त्रिषु राशिषु विशोध्यन्ते। तदा यद शेषम लभ्यते तद शेषम भवति कोट्यांशाः, गम्यांशाः। प्रथमे पादे त्रिराशिषु गतांशान भुक्तांशान विशोध्यन्ते, तदा शेषत्वेन यद लभ्यते तद भवति, तद शेषम भवति, तद शेषम भवति कोट्यंशाः। कोट्यंशाः ये भवन्ति त्रिराशिषु विशोधनेन, त्रिराशिषु विशोधनेन कोट्यंशाः। कोट्यंशानां या कोटिज्या, भुजांशानां या भुजज्या साधनीयम्। अत्र क्रॉस वेरिफिकेशन अपि भवति मित्राणि। क्रॉस वेरिफिकेशन नाम प्राक् यत्र ज्या साधनमत्र अस्माभिः श्रुतं, तत्रैव कर्मज्यायाः मानं वा ज्यायाः मानमत्र तत्र अस्माभिः पठितं। तत्रैव ज्यामानानि चतुर्विंशति ज्यामाने ज्यापिण्डानां मानानि अपि तत्र उपदिष्टानि। ततः साक्षात् उत्कर्मज्यायाः मानमपि प्रदत्तानि वर्तन्ते। उत्क्रमज्यानाम् उत्क्रमः, उत्क्रम नाम विपरीत क्रमेण यदा गच्छति तदा उत्क्रमः। तत्र प्रथमे पादे कर्मज्यायाः ज्ञानाय किं कर्तव्यम्? ये भुजांशाः भवन्ति तेषां कृते यथा ज्यामानं तद्वदेव कर्तव्यम्। परन्तु ये कोट्यंशाः प्रथमे पादे सन्ति, तेषां कृते उत्कर्मज्यामानेन एव तस्य ज्ञानं भवितुमर्हति, न तु कर्मज्यायाः मानेन। ध्यानेन पश्यन्तु मित्राणि। अत्र केचन केचन यथा कर्मज्यायाः मानं क्रियते तद्वतेव कोट्यंशानां ज्या मानं ये साध्यन्ति, तेषां कृते समीचीनम् उत्तरं न आयाति। अरे एक एक जगह पर हम आगे चलेंगे, दूसरी जगह उल्टा चलेंगे।
क्योंकि डेस्टिनेशन डेस्टिनेशन वर्तते उच्चे त्रिभान्तरे षड्भान्तरे नवभान्तरे डेस्टिनेशन नवभान्तरे पॉइंट तद् वर्तते। अतः यदि प्रथम डेस्टिनेशन पॉइंट वर्तते उच्च नामक स्थानं, तदा तस्मिन्नेव पादे द्वितीय डेस्टिनेशन वर्तते, आधारः वर्तते त्रिभान् त्रिभा त्रिभा यत्र समाप्तं याति। अरे भैया 90 डिग्री पे जो पॉइंट्स बनेगा, पहले तो उच्च हो गया और दूसरा ये स्थान बनेगा, ये ये स्थान बनेगा। तदा तत्र किमस्ति, अतः प्रथमे पादे भुजांशानां ज्या कर्मज्या रूपेण साधनीया, कोट्यंशानां ज्या उत्क्रमज्या पिण्डैः साध्यन्ते। तदा तदा किं क्रियते, यदि प्रथम पादे यदमानम् आगतं, द्वितीय पादे यदमानम् आगतं, प्रथमे पादे यदमानं भुजज्या रूपेण आगतं, प्रथमे एव पादे कोट्यंशानां मानं यथा आगतं, तदा किं कर्तव्यं, तदा अनयोः योगः क्रियते, अनयोः योगः क्रियते। भुजांशानां ज्या भुजज्यायाः, कोट्यांशानां कोटिज्यायाः, भुजज्यायाः कोटिज्यायाः अनयोः योगः क्रियते। यदि स योगः अष्टत्रिंशताधिक चतुर्त्रिंशत्शतं कलामितं स्यात्, 3438 तुल्यं यदि स्यात्, तदा गणितं समीचीनं भवति, अन्यथा गणिते त्रुटि भवति। अरे क्रॉस वेरिफिकेशन भाई, इज अ क्रॉस वेरिफिकेशन, उत्तर की पड़ताल कर रहे हैं, इन्वेस्टिगेशन तत्र भवति। यतोहि यदि इन्वेस्टिगेशन न भवति तदा शास्त्रस्य प्रासंगिकता कदापि न सिद्ध्यति। वराहमिहिरेण साक्षात्मेव उक्तं व्यक्ति प्रत्यक्ष परीक्षणैः, शास्त्रे यद् लिखितं तद्वत् आचरणीयम् इति शास्त्रः अपि न वदति। शास्त्रे यद् लिखितं तद् गृहीतव्यं सर्वादौ, तदा मननं निदिध्यासेन प्रयोगेन तस्य सिद्धिः भवितुमर्हति। अतः तदेव कर्तव्यम्। अतः प्रथमे पादे ये गतांशाः केन्द्रं, पुनः एकवारं, प्रथमे पादे मंदोच्चात् ग्रह विशोधनेन, मध्यम ग्रह विशोधनेन मंद केन्द्रं भवति। यदि मंद केन्द्रं, यदि मंद केन्द्रं द्विभात न्यूनं स्यात्, तदा प्रथमे पादे तस्य स्थितिः, तदा ये केन्द्रांशाः, ये गतांशाः, ये भुजांशाः सन्ति, तेषां ज्ञायते, यथा ज्यामान सूत्रं पूर्वमेव उपदिष्टम्। एवमेव ये गतांशाः भवन्ति प्रथमे पादे, तान् गतांशान् त्रिराशिषु विशोध्यते। घटा देंगे 3 राशि में से गतांश, तदा यदमानं भवति तद्मानं भवति कोट्यंशाः। कोट्यंशाः ते वर्तन्ते, ते गम्यांशाः, यतोहि ते अपि भोगनीया वर्तते। प्रथमे पादे, प्रथम पादस्य पूर्ति कदा, ये अंशा भुक्ताः तान् त्यक्त्वा ये अंशा अवशिष्टा तेव गम्यांशाः। अतः प्रथमे पादे कोट्यंशा गम्यांशा भवन्ति। पहले पाद में भाई गतांश भुजांश हुए और गम्यांश कोट्यंश हुए। तद्वत् द्वितीय पादे ततः विपरीतं भवति। किमर्थं, यतोहि एकवारं चित्रे पश्यतु, येन इतोपि सम्यक्तया ज्ञानं भवति इति मया भावयामि। अत्र पश्यन्तु, अत्र उच्चः, अत्र उच्चः
मन्दोच्चः अत्र भवति प्रथम डेस्टिनेशन, प्रथम पॉइंट गणनायाः। द्वितीय पॉइंट अत्र वर्तते, द्वितीय चिह्नं, द्वितीय स्थानं। तृतीय स्थानम् अत्र भवति, चतुर्थस्थानम् अत्र एतावत् चत्वारि स्थानानि भवन्ति अत्र। प्रथमं यदि इतः आरभ्य एतावत् पर्यन्तं यदि अत्र मध्यम ग्रह अस्ति तदा उच्चात् एतावत् अन्तरम् अस्ति, तदा एतावत् अन्तरं गतांशाः भवन्ति। इतः एतावत् पर्यन्तम् अंशाः गतांशाः, केन्द्रांशाः, भुजांशाः। भुजांशानां ज्या भवति भुजज्या। एतस्य साधनं सूत्रद्वारा कर्तव्यम्। राशि लिप्ताष्टमो भागः प्रथमं जातम् उच्यते तत्तद्विभक्तलब्धो न मिश्रितं तद्द्वितीयम् अनेन सूत्रेण। तदा प्रथमे पादे के अंशाः अवशिष्टांशाः, तदा इतः आरभ्य एतावत् पर्यन्तं 90 अंशाः वा तदीयराशयः। अतः केन्द्रांशान् भुजांशान् त्रिराशिषु विशोध्यते, तदा एतद् मानम् अस्माभिः प्राप्यते, एतावत् मानम् अस्माभिः प्राप्यते। तद् मानं भवति कोट्यंशाः। कोट्यंशानां ज्या एतद् ज्या भवति, एषा ज्या भवति, ज्या भवति सा ज्या क्या का ज्या भवति कोटिज्या। कोटिज्या कोज्या अपि तस्य कृते कुत्रचित् लिख्यते। कोज्या कोटिज्या अत्र भवति भुजज्या। अत्र पश्यन्तु, वृत्तस्य प्रथमपादे गतांशाः ये भवन्ति ते एव भुजांशाः, तेषां ज्या भुजज्या। ये अवशिष्टांशाः गम्यांशाः भोग्यांशाः ये वर्तन्ते ते भवन्ति कोट्यंशाः। ते किं भवन्ति? कोट्यंशाः। कोट्यंशानां ज्या कुज्या, गतांशानां भुजांशानां ज्या भुजज्या। द्वितीय पादे पश्यन्तु, यदि मध्यम ग्रह स्थानम् अत्र मध्यम ग्रह स्थानम्, यदि अत्र मध्यम ग्रहस्य स्थानमस्ति तदा त्रिराशितः तस्य ज्ञानं सर्वादौ तो केन्द्रं ज्ञायते। यदि मध्यम ग्रह अत्र अस्ति तदा उच्चात् मध्यम ग्रह विशोधनेन अंतरं भवति। यद् अंतरम् अस्माभिः प्राप्यते तद् अंतरं भवति त्रिराशितः अधिकं मानं, षड्राशितः न्यूनं मानं यदि अस्ति तदा द्वितीय पादे तस्य स्थितिः। तदा ज्ञानं कथं क्रियते? इतः आरभ्य एतावत् पर्यन्तं ये अंशाः भवन्ति ते भवन्ति कोट्यंशाः। इतः आरभ्य एतावत् अत्र एते गतांशाः अपि भवन्ति, यतोहि एते व्यतीताः अंशाः। इतः आरभ्य एतावत् पर्यन्तं वस्तुतः इतः आरभ्य एतावत् पर्यन्तम् अंशाः व्यतीताः, परन्तु त्रयाणां राशीनां गणना तु प्रथमे पादे अभवत्। अतः यदि उच्चात् मध्यम ग्रह विशोधनेन यदि मानं त्रिराशितः अधिकं षड्राशितः न्यूनं स्यात् तदा केन्द्रे त्रिराशि विशोध्यते। तदा किं भवति? तदा द्वितीय पादस्य गणनायोग्य कालः, गणनायोग्य मानं प्राप्तम्। अरे इसकी गणना तो हो चुकी है प्रथम पाद की, अब इतना तो घटाओ। अतः प्रथम पादस्य मानं नाम त्रिराशयः तत्र केन्द्रात् विशोध्यन्ते। तदा यद् मानं भवति तद् मानं भवति
गतांशाः, अतः इतः आरभ्य एतावत् पर्यन्तम अंशः व्यतीतः। स्पष्ट हो गया? या यहां से यहां तक हमारा केंद्र आया, अर्थात केंद्र का मान 3 राशि से ज्यादा है और 6 से कम है, तो 3 राशि उसमें से घटा दी ताकि हमारा बीता हुआ मान आ जाए, गतांश हो गया। द्वितीय पादे गतांशाः कोट्यंशा भवन्ति, प्रथम पादे गतांशाः भुजांशा भवन्ति, प्रथम पादे भुजांशाः गतांशाः भुजांशा भवन्ति, परंतु द्वितीय पादे गतांशाः कोट्यंशा भवन्ति। ये गम्यांशाः, गम्यांशा नाम ये गण भोग्य भोग्यांशा भवन्ति, एते अग्रे भुक्तर्थम एते भवन्ति, भोग्यर्थम एते अंशाः भवन्ति, अतः एतेषां नाम भवति गम्यांशाः। एतद् भवति गतांशाः। गतांशानां ज्या अत्र द्वितीय पादे कोट्यंशाः, ये भोग्यांशा भवन्ति, ये गम्यांशा भवन्ति, तेषां ज्या भवति भुजज्या, अत्र भुजज्या, अत्र कोटिज्या। ये तो ही कोट्यंशानां ज्या कोटिज्या। अत्र पश्यन्तु वित्तानि, प्रथम पादे गतांशानां ज्या भुजज्या, अर्थात भुजांशानां ज्या भुजज्या, गम्यांशानां ज्या गम्यांशा कोट्यंशा भवन्ति, कोट्यंशानां ज्या कोज्या कोटिज्या। परंतु द्वितीय पादे गतांशानां ज्या गतांशा भवन्ति कोट्यंशा, गतांशानां ज्या भवति कोटिज्या। द्वितीय पादे ततः विपरीतं भवति। एवमेव गम्यांशानां ज्या भुजज्या, गम्यांशा भवन्ति भुजांशा द्वितीय पादे। एवमेव तृतीय पादे अपि कर्तव्यम्। यदि ग्रहस्थानमत्र अस्माभिः मन्यते तदा तस्य ज्ञानं कथं भवति? उच्चात मध्यम ग्रह विशोध्यते। जब उच्च में से मध्यम ग्रह को घटाया तो मंद केंद्र मिला। यदि मंद केंद्र का मान 6 राशि से ज्यादा है और 9 राशि से कम है, यदि मंद केंद्रम षड्भातः अधिकम नवभातः नवराशितः न्यूनम स्यात्, अत्र मध्यम ग्रह। एतस्य अभिप्रायः किम्? उच्चात मध्यम ग्रह विशोधनेन मानं भवति षड्राशितः अधिकम्। षड्राशि तो इतः आरभ्य तावत् पर्यन्तम्। षड्राशि नाम गणना तो जाता, अतः केंद्रात् षड्राशि विशोध्यन्ते। जब द्वितीय पाद में किया था तो 3 राशि घटाई थी, क्योंकि उसका गणित हो चुका है। जब तीसरे पाद में है तो 6 राशि घटानी पड़ेगी, इनका गणित हो चुका है। अतः यदि तृतीय पादे ग्रहस्य स्थानमस्ति तदा गणना कथं कर्तव्या? तदा षड् राशि विशोध्यन्ते केंद्रात्, तदा एतावत् मानम् अस्माभिः प्राप्यते। एतावत् मानम् षड् राशि स्टार्टिंग पॉइंट तः प्रारंभ स्थानात् मध्यम ग्रह यावत् एते अंशा भवन्ति। अत्र भुजांशाः गतांशाः, गतांशानां ज्या भुजज्या। अत्रापि पश्यन्तु ध्यानेन, इतः अपि अग्रे गच्छति, इतः अपि अग्रे गच्छति, परन्तु इतः ह्रासः। यतोहि अत्र पश्यन्तु, रेखायाम् अंतरं पश्यतु। एषा रेखा सर्वाधिक वृहदा रेखा, ततः न्यूनम् एवमेव अत्र तु किञ्चिदमेव। अतः अत्र ह्रासः, अत्र पश्यन्तु, अत्र सर्वदा वृद्धि, अत्र वृद्धि, यहाँ पर बढ़ रहा है और यहाँ पर घट रहा है। इसीलिए गणना का क्रम प्रथम पाद में अलग है, द्वितीय में अलग है। पुनः देखिए, यदि केंद्रम षड राशितः अधिकम नवराशितः न्यूनम स्यात्, नवराशि का डेस्टिनेशन पॉइंट ये है। इतः एतावत् पर्यन्तं 90 अंशाः, 90 अंशाः एतावत् पर्यन्तम् अस्ति। क्षमामि, 90 अंशाः नास्ति, 270 अंशाः एतावत् पर्यन्तं 270
अशीत्यादिक 100 इतः एतावत् पर्यन्तं भवति। अर्थात उच्चात यदि 270 डिग्री तः न्यूनम यदि केंद्रम स्यात् षड राशितः अर्थात अशीत्यादिक 100 तथा अंशा अधिकाः, कुछ नहीं अंश बना दिए हैं और कुछ नहीं। षड राशितः अधिकाः यदि केंद्रम स्यात् तदा केंद्रात् षड राशि विशोध्यन्ते तदा गणना योग्य अंशाः अवशिष्टाः भवन्ति। ते अंशाः भवन्ति गतांशाः, गतांशाः भवन्ति भुजांशाः, भुजांशाः नामजा भुजज्या। एवमेव अत्र ये अंशाः गम्यांशाः भवन्ति, गम्यांशाः। अत्र कोट्यंशाः ये भवन्ति। कोट्यंशाः नाम लंबवत रेखा यत्र दृश्यते, ये लेटी हुई रेखा है। इसको हमेशा लेटी हुई रेखा चाहे पहले पाद में हो या दूसरे में कोई में हो, उसको भुज कहते हैं। और जो उसके ऊपर खड़ी रहती है रेखा, ऐसे कोई रेखा रहेगी, उसको कोटि कहते हैं, लंब कहते हैं उसको। अत्र कोटि, एषा कोटि, एतद् भवति कोट्यंशाः, एतद् भवति भुजांशाः। प्रश्न हाँ जी, ध्वनि आयाति कुत्रचित् प्रश्नः अस्ति वा एतस्मिन् प्रसङ्गे? किमपि वक्तव्यं? म्यूट् करोतु, समीचीनं। पश्चात् प्रश्नानि भवेत्। अस्तु, यदि केन्द्रं षड्राशितः अधिकं नवराशितः न्यूनं स्यात् तदा केन्द्रात् षड्राशि विशोधने नियतमानं भवति, तद्मानं भवति गतांशाः, भुजांशाः, भुजांशानां ज्या भुजज्या। तान् अंशान् नाम यदि केन्द्रं मानं, यद् केन्द्रं मानम् अस्ति तस्य नवराशितः विशोधनं क्रियते तदा एतावत् मानम् अस्माभिः प्राप्यते। तदा तद्मानं भवति गम्यांशाः, कोट्यंशाः, तस्य अपरनामं भवति भोग्यांशाः। एतद् भवति भुजांशाः, गतांशाः, तेषां ज्या भुजज्या। अत्र कोट्यंशाः ये भवन्ति तेषां ज्या कोटिज्या एव। अत्र पश्यन्तु, अत्रापि वृद्धि, क्रमशः वृद्धिः भवति, उत्तरोत्तर वृद्धि, यतोहि कर्मज्या अत्र भवति। इतमानम् अत्र भवति, इतमानम् अत्र, अत्रापि वृद्धिः, परन्तु अत्र ह्रासः। अत्र पश्यन्तु रेखायां ह्रासः, अत्र सर्वाधिक लघ्वी, अत्र क्रमशः ह्रासः। प्रथमे पादे वृद्धि, द्वितीय पादे अपि वृद्धि। अतः प्रथम पादे गतांशा भुजांशा भवन्ति, भुजांशानां ज्या भुजज्या। एवमेव तृतीय पादे गतांशा भुजांशा भवन्ति, भुजांशानां ज्या भुजज्या वा गतांशानां ज्या भुजज्या। तर्हि प्रथम पादे ये गम्यांशाः भवन्ति, गम्यांशाः ये भवन्ति, कोट्यंशाः गम्यांशाः ये भवन्ति, गम्यांशाः कोट्यंशाः ये भवन्ति, तेषां ज्या कोटिज्या, कोज्या वा। एवमेव चतुर्थे पादे अपि भविष्यति, परन्तु न क्षमामि, प्रथमे पादे ये गम्यांशाः भवन्ति तेषां ज्या कोटिज्या। कोटिज्या यथा अस्ति, कोटिज्या मानं भुजज्याया मानम्। अत्र पश्यन्तु, कोटिज्या प्लस भुजज्या बराबर एतद् मानम् अस्ति त्रिज्यायाः मानम्। त्रिज्या का मान क्या होगा? अरे पूरे का मान निकाल लेंगे तो 24वीं ज्या पिंड का जो मान है वही त्रिज्या का मान है। 90 अंश की ज्या पहले ही बता दी थी। 24वीं ज्या पिंड यानी 24वीं ज्या पिंड का मतलब हुआ कि 90 अंश की ज्या। 90 अंश की ज्या हमेशा त्रिज्या होगी, जो 34 और 38 कला के तुल्य है। यदा भुजांशा ये भवन्ति, ये कोट्यंशा ये कोटिज्या भवति, ये भुजज्या भवति। अनयोः योगः यदि क्रियते, यदि सा योगः त्रिज्यामानतुल्यम् अर्थात 38 चतुर्त्रिंशत् शतं कला पर्यन्तं यदि मानं स्यात् त्रिज्यामानं, तदा त्रिज्यामानम् अस्ति त्रिज्यामानतुल्यम्। अतः तृतीय पादे गतांशानां ज्या भुजज्या, गम्यांशानां ज्या
कोट्यंशानां ज्या भोग्यांशानां ज्या कोज्या भवति कोटिज्या। कोटिज्या। अत्र पश्यन्तु, यदि मध्यम ग्रहस्य स्थिति अत्र अत्र नाम चतुर्थे पादे कथम ज्ञायते चतुर्थे पादे मध्यम ग्रहस्य स्थिति? उच्चात् उच्च उच्चः यत्र अस्ति ततः मध्यम ग्रह विशोध्यते, तद्मानं भवति केंद्रम। केंद्रम केंद्रम यदि केंद्रम यद् भवति तद् केंद्रम नवराशितः अधिकः। तदा चतुर्थे पादे, अरे भाई 9 राशि से ज्यादा मान होगा जब केंद्र का, तब कहेंगे चौथे पाद में है। जब चौथे पाद में है तो कैसे गणना करेंगे? अब देखिए यहां से हमने लंब डाला, एते भवन्ति एते भवन्ति एते एतद् मानं वर्तते कोट्यंश कोट्यंश, एतद् मानमस्ति गतांश। गतांशानां ज्या कोट्यंशानां ज्या अत्र चतुर्थे पादे किं भवति? भवति कोज्या। चतुर्थे पादे ये गम्यांशाः भवन्ति, गम्यांशाः तेषां ज्या तत्र भवति भुजज्या। तदा आहत्य किं वक्तुं शक्यते? प्रथमे पादे गतांशानां ज्या भुजज्या, गम्यांशानां ज्या कोटिज्या। तद्वत् तृतीय पादे गतांशानां ज्या भुजज्या, गम्यांशानां ज्या कोटिज्या भवति। परंतु ततः विपरीतम द्वितीय चतुर्थे पादे युग्मे पादे, युग्म नाम समपादे, द्वितीय चतुर्थे च पादे, द्वितीय पादे गतांशाः नाम ज्या कोटिज्या, गम्यांशानां ज्या भुजज्या। एवमेव चतुर्थे पादे गतांशानां ज्या कोटिज्या, गम्यांशानां ज्या भुजज्या भवति। अनेनैव प्रकारेण भुजज्यायाः कोटिज्यायाः संबन्धित ज्ञानम् अत्र उपस्थापितम्। यदि एतावत् पर्यन्तम् अस्माभिः ज्ञानमस्ति तदैव अग्रे गन्तुं शक्नुमः, अन्यथा अग्रे गति न भविष्यति, अग्रे क्लेशः अनुभूयमानमस्ति एव। अतः सर्वादौ उच्चः कः, ग्रहस्य उच्चः कः, यस्य ग्रहस्य उच्चः स्वीकृतः तस्य एव मध्यमा स्थितिः ज्ञातव्या, तस्य एव मध्यमा स्थितिः विज्ञाय तदा उच्चम अपि प्राप्तम, सूर्यस्य वा चंद्रस्य वा सूर्यादारभ्य सर्वेषां ग्रहाणाम् उच्चः प्राप्य तस्यैव मध्यमा स्थितिः प्राप्य उच्चात् मध्यम ग्रहस्य स्थितिं विशोध्य केंद्रं ज्ञातव्यम्। यदि केंद्रं त्रिराशितः न्यूनं स्यात् तदा प्रथमे पादे, यदि त्रिराशितः अधिकं षड्राशितः न्यूनं स्यात् तदा द्वितीये पादे, यदि केंद्रं षड्राशितः अधिकः नवराशितः न्यूनं स्यात् तदा तृतीय पादे, यदि केंद्रं नवराशितः अधिकं षड्राशितः न्यूनं क्षमामि यदि केंद्रं नवराशितः अधिकं द्वादश राशितः न्यूनं स्यात् तदा चतुर्थे पादे तस्य स्थितिः अस्ति। यदि प्रथमे पादे केंद्रम् अस्ति तदा गणनायाः क्रमः अस्ति, ये गतांशाः भवन्ति ते एव भुजांशाः, भुजांशानां ज्या भुजज्या वा गतांशानां ज्या गतज्या भवति, तदतु सत्यं, परन्तु गतांशानां ज्या भुजज्या वक्तुं शक्यते तत् दोषः। यतो हि द्वितीय पादे गतांशाः कोट्यंशाः भवन्ति, कोट्यांशानां कोटिज्या। अतः एतद् मा वक्तव्यम्, किं गतांशानां ज्या भुजज्या इति मा वक्तव्यम्, तस्य संस्कारः मा कर्तव्यः।
किमर्थम यतो हि प्रथमे पादे गतांशानां ज्या भुजज्या, द्वितीय पादे गतांशानां ज्या कोटिज्या, अतः गतांशानां ज्या गतज्या तु भवति, परंतु कोटिज्या भुजज्या तु परिस्थिति वशात एव भवति। अरे बदल जाता है देखकर परिस्थिति। ये गतांश जो हैं बदल जाते हैं। गतांश पहले पाद में भुजांश होकर भुजज्या बनाते हैं, दूसरे पाद में गतांश कोट्यंश होकर कोटिज्या बनाते हैं। इसीलिए गतांशानां ज्या गतज्या तु भवति, परंतु गतांशानां ज्या भुजज्या वा कोटिज्या एव भवति इति वक्तुम न शक्यते। इदमित्थम नास्ति। इसको ध्यान रखना है, ये बहुत ध्यान पूर्वक बात है, नहीं तो गड़बड़ा जाएगा खेल। अतः प्रथम पादे गतांशानां ज्या भुजज्या, गम्यांशानां ज्या कोटिज्या भवति। द्वितीय पादे गतांशानां ज्या कोटिज्या, गम्यांशानां ज्या भवति भुजज्या। तृतीय पादे यथा प्रथमे पादे गतांशानां ज्या भवति भुजज्या, कोट्यंशानां ज्या गम्यांशानां ज्या भवति कोटिज्या। चतुर्थे पादे ततः विपरीतम, ये गतांशा भवन्ति गतांशानां ज्या भवति कोट्यंशाः कोटिज्या, गम्यांशानां ज्या भवति भुजज्या। एवमेव प्रकारेण भुजज्यायाः कोटिज्यायाः सम्यक् ज्ञानम् अस्माभिः प्राप्यते। तेन ज्ञानेन एव अग्रे गन्तुं शक्नुमः। अब भाई खेल प्रारंभ होगा। अब खेल होगा, समझ लीजिए। अब खेल गणित का प्रारंभ होगा। अब यहां से रणवेरी वादन कालोयम प्रारंभ होगा। अब यहां तक जिसने नहीं किया वह गणित करके अभ्यास कर ले। मैं एक चाहता हूं कि मैं 2 कक्षाएं यानी अन्य किसी समय में लूं जो मध्यमाधिकार के सभी गणितीय प्रक्रियाओं को समझा दे, और उसके बाद हम यानी इसमें ऐसे ही चलते रहेंगे जैसे चलते हैं। यथा गच्छामः तद्वतेव गच्छामः एव अत्र, परंतु अन्यत्र हिंदी भाषायां ये विलंबेन विलंबेन आगताः तेषां कृते संस्कृते क्लेशः अनुभूयमानः अस्ति। तेषां सौकर्याय तस्यापि रिकॉर्डिंग कुर्मः। सौकर्याय हिंदी भाषायाम् अपि वक्ष्यामि तर्हि अन्यत्र कक्षा भविष्यति वा रिकॉर्डिंग कृत्वा प्रेषयामि। रिकॉर्डिंग कृत्वा प्रेषयामि तत्र तत् समीचीनमस्ति। यतोहि इतस्ततः अनवधानम् अपि भवति चेत् तदा तत्रापि क्लेशः अनुभूयमानमस्ति। कक्षायां क्लेशः नास्ति, परन्तु रिकॉर्डिंग दर्शने तत्र क्लेशः अनुभूयमानमस्ति। कक्षायां यदि संवादः नास्ति तदा कथं कक्षा? कक्षायां तु संवादः हिताय एव, परन्तु यदि रिकॉर्डिंग प्रचलति तं दृष्ट्वा नियोगेन यस्मिन् दिने माधव महोदय न सन्ति तदा अपि तेषाम् आशीर्वादम् अस्मासु आसीत्। विस्मये पादे अनयोः भुजकोटिज्याययोः योगः समपादयोः कस्मात् संशोधनीयम्। कस्मात् संशोधनीयम् नाम माधव महोदय कस्मात् संशोधनीय नाम किं? तर्हि कक्षायाः पश्चात् तस्य अस्तु अस्तु पृच्छतु प्रासङ्गिकता वर्तते। पृच्छन्तु। तत्र योगः तत्र समांशे तत्र कस्मात् संशोधनीयम् इत्युक्ते तत्र षड्राशीदः संशोधनीयं वा अथवा षड् त्रिकोणाः सन्ति खलु? अत्र पश्यन्तु, प्रश्ने अस्पष्टता तदपि अहं भवतः भावं विज्ञाय
भवतः भावरूपी प्रश्नं स्वीकृत्य वदामि। प्रथमपादे भुजज्यायाः ज्ञानं कृतं, कोटिज्यायाः ज्ञानं कृतम्। मीडियम् अनयोः योगः त्रिज्यातुल्यः भवेत्। अवगतम् अवगतम् द्वितीयपादे हा, भुजज्यायाः कोटिज्यायाः योगः अपि त्रिज्यातुल्य एव। तर्हि यतोहि प्रत्येकपादस्य अध्ययनम् अत्र क्रियते, प्रत्येकपादस्य गणना पृथक् पृथक् अस्ति। अतः प्रथमे पादे, द्वितीये पादे, तृतीये वा चतुर्थे कस्मिन्नपि पादे गतांशः वा भुजांशाः भवेत्। तर्हि योगः तु भुजज्यायाः कोटिज्यायाः अनयोः योगः तु त्रिज्यातुल्य एव भवति। यथा केन्द्रात् परिधिं पर्यन्तं कुत्रापि रेखा क्रियते चेत् तदा त्रिज्यातुल्या एव। अवगतं न वा? अवगतम् अवगतम् 90+. जी। यदि कुत्रचित् इतोपि क्लेशः अस्ति चेत् तदा प्रष्टव्यम्। अवगतम् अवगतम् अस्तु। अत्र अस्माभिः यद् अद्य स्वीकृतं तस्य उदाहरणं स्वीकुर्मः। उदाहरणं नाम अग्रे यद् वर्तते ज्ञानम् एतस्मिन् प्रसङ्गे तद् ज्ञानम् उदाहरणत्वेन एव अस्ति, अतः तस्य उपस्थापनं करोमि। लिप्ता तत्त्वयमयि भक्ताः लब्धं जापिण्डकं गतं गतगम्यान्तरं तदाभ्यस्तं विभज्ये तत्त्वलोचनैः। तदा इष्ट चापांशा ये भवन्ति, इष्ट चापांशा ये भवन्ति, तेषाम् आधारेण ज्यादि साधनं कथं भवेत् तस्य विषये अत्र उपस्थापनं भवति। एकवारं लिप्तः तत्त्व यमयि भक्तः। अत्र लिप्त शब्दः, लिप्त नाम कला, तत्त्व पंचविंशति तत्त्वानि, यम यम शब्देन अंकद्वयम्, अंकानाम वामतो गति इत्यनेन तत्त्व यम शब्देन एतावत् कला लिप्त लिप्त तत्त्व यमयि इत्यस्य अभिप्रायः अस्ति 225 कला, पंचविंशत्याधिक द्विशतम्। माधवन जी एतस्य पृष्ठस्य प्रेषयामि, एतत् पृष्ठं समूहे प्रेषयामि। तर्हि अत्र यदि अवधानं भवेत् तदा इतोपि समीचीनं भवति। तर्हि अत्रैव अवधानं भवेत्। तत्त्व नाम कला, कलात्मकमानं यद् क्रियते तत्त्व कलात्मकमानं कर्तव्यं। कस्य? तत्त्व पंचविंशति तत्त्वानि, यमः शनिश्च, अतः यम शब्देन अंकद्वयम्,
तत्त्वयम इत्यनेन किमस्ति? तत्त्वयम इत्यनेन किमस्ति? अंकानां वामतो गति इत्यनेन तत्त्व अत्र पृष्ठे, यम अत्र अग्रे, वामतः गति अस्ति, वामतः गति एवं चलति अंका। अतः तत्त्वयम शब्देन 25+200 यमैः भक्ताः, भक्तानाम भागः दीयते, अनेन भागः दीयते, अनेन विभज्यते, अनेन विभज्यते। तदा लब्धम यद भवति, लब्धम नाम भागफल, भागफलम यद प्राप्तम तद गत ज्यापिंडकम भवति। गत गतम ज्या पिंडकम। अत्र उदाहरणं स्वीकुर्मः। अत्र भवति मध्यमगरः अस्माभिः कल्पितः। अत्र मानं मानं स्वीकुर्मः। अनयोः मध्ये उच्चात् उच्चात् मध्यमगरः विशोधनेन पश्यामः। अत्र अंशाः भवन्ति। अत्र राशिद्वयं 10 अंशाः, राशिद्वयं 10 अंशाः केन्द्रं। केन्द्रम् अत्र किम् अस्माभिः स्वीकृतं? केन्द्रं किं स्वीकृतं? राशिद्वयं 10 अंशाः। तदा एतस्य कलादिमानं सर्वादौ कर्तव्यं। तदा एकस्मिन् राशौ 30 अंशाः, तदा 30 अंशाः, एकस्मिन् राशौ 30 अंशाः, अतः 30 संगुण्यते। तदा 10 अंशाः इतोपि युज्यते, तदा भवति 70 कला। 70 कलामानम् अत्र अस्ति। 70 अंशात्मक मानं, क्षमामि प्रमादवशात् मया उक्तम्। अत्र राशिद्वयं प्रत्येकस्मिन् राशौ 30 अंशाः, अतः 30 संगुण्यते, 10 अंशाः इतोपि योज्यन्ते, तदा 70 अंशात्मकं मानं, 70 अंशात्मकं मानम् अस्ति। अत्र कलात्मक मानं क्रियते। तदा किं भवति? एतावत् मानम् अस्ति कलात्मक मानं 4200। एतावत् मानम् अस्ति भुजांशाः। अत्र गतांशाः एते वर्तन्ते, एते भवन्ति भुजांशाः। तदा भुजांशेषु ज्या का तस्य ज्ञानम् अत्र उपस्थाप्यते। ज्या अत्र पश्यन्तु, भुजांशा ये वर्तन्ते तत्र लिप्ता तत्त्वयमयी भक्ताः क्रियन्ते, अर्थात 25+200 इत्यनेन विभज्यते। अत्र एकवारं गतम्। अत्र कतिवारम्? 8 वारं कदाचित् गतम्।
दृश्यते वा मित्राणि? अत्र पश्यन्तु, सर्वादौ किं कृतं? सर्वादौ मन्दोच्चाः यद्वर्तते ततः मध्यमगतः विशोध्यते, तदा केन्द्रं प्राप्तं। केन्द्रं नाम मन्दकेन्द्रम्, यतोहि मन्दोच्चात् विशोधितम्। यदि अत्र शीघ्रोच्चः स्वीकृतः चेत् तदा शीघ्रोच्चात् मध्यमगतः विशोध्यते चेत् तदा केन्द्रं शीघ्रं प्राप्तं, शीघ्रकेन्द्रम्। अत्र केन्द्रं प्राप्तम्। अत्र केन्द्रम् अन्तररूपेण मन्दोच्चात् मध्यमगतः विशोधनेन एतावत् अन्तरं प्राप्तम् इति अस्माभिः कल्पितम्। तदा अत्र राशि अंशरूपेण एतद् मानम् अस्ति, राशि अंशरूपेण। तदा एतस्य मानस्य किं कर्तव्यम्? सर्वादौ अंशात्मकं मानं क्रियते 30 संगुण्य राशिषु। राशिद्वयं 30 संगुण्य षष्ठी, 10 अंशाः विशोधनेन 70 भवति। तदा 70 अंशाः भवन्ति। 70 अंशेषु कलात्मक मानं क्रियते, लिप्त क्रियते। तदा 4200 द्विशतम् अधिक 400 कलामितं भवति गतांशाः भुजांशाः। तदा एतस्य ज्ञायते। कथं ज्ञायते? अत्र एतावत् मानमस्ति, एतावत् मानमस्ति, एतद् मानमस्ति भुजकला मानं, भुजकला भुजकलामानं। यतोहि एते अंशाः भुजांशाः, अत्र भुजांशा लेखने दोषः। यतोहि एतावत् पर्यन्तम् एते भुजांशा भवन्ति, एते 70 अंशाः भुजांशा भवन्ति, परन्तु 4200 भुजकला अस्ति, न तु भुजांशाः। अंशा तु अंशेषु भवन्ति, परन्तु कला तु कलायामेव अस्ति। अत्र पश्यन्तु, अतः किं क्रियते? कलात्मक माने 25+200 इत्यस्य विभज्यते, तदा भवति 18 संख्या। 18 चापाः व्यतीताः, अतः गतचापाः भवति 18। एतेषां ज्या कति व्यतीताः? 18 ज्या अव्यतीताः। 18 चापेषु 18 गतज्या व्यतीताः। अनेन अस्माभिः ज्ञायते। अत्र पश्यन्तु, शेषत्वेन एतद् प्राप्तं। शेषम्, अस्मिन् शेषे किं मानमस्ति? एतस्य मानमपि अत्र ज्ञातव्यम्। अत्र पश्यन्तु, 18 लब्धिरूपेण 18 प्राप्तम्, अर्थात् गतचापः 18, गम्यचापः भवति 19। तदा एतस्य ज्या का? ज्या 18तमी चापस्य ज्या 19तमी चापस्य ज्या का? अत्र पश्यन्तु, 18तमी चापस्य ज्या भवति 19तमी चापस्य ज्या भवति। अत्र पश्यन्तु, अत्र भुजकलायां 25+200 इत्यस्य विभागः दीयते। लिप्ता तत्त्वयमी भक्ता क्रियते। तदा भागफलत्वेन गतचापाः अस्माभिः प्राप्ताः। गतचापानां ज्या अत्र भवति 770+1 कलामितम्। तदा एवमेव इतः एषा मानं भवति, एतद् मानं वर्तते
चापानां गत चापाः अष्टादश अष्टादश चापानां ज्या भवति एतावत् अर्थात अष्टादशतमी चापस्य ज्या अष्टादशतमी ज्या अत्र गम्य गम्य यद् भवति अग्रिम यद् वर्तते तद् भवति नवदश चापः नवदशतमी चापस्य मानं भवति षट्पञ्चाशदधिक शतं कलामितं तदा अनयोः अन्तरं क्रियते गतगम्यान्तरम् नवदशतमी चापस्य मानम् अधिकम् अतः अत्र विशोध्यन्ते गम्य चापः नवदशतमी ज्या भवति गत चापः भवति अष्टादशतमी तस्य ज्या भवति एतावत् अन्तरमत्र अस्माभिः प्राप्यते अत्र पुनः पश्यन्तु अत्र अष्टादशतमी चापस्य ज्या भवति सप्तसप्तत्याधिक एकत्रिंशत् कला नवदशतमी चापस्य ज्या भवति एतावत् षट्पञ्चाशदधिक द्वित्रिंशत् शतं कलामितं तदा नवदशतमी चापः अर्थात गम्यचापात् गतचापः विशोध्यते तदा अन्तरं भवति एतस्य नाम भवति गतगम्यान्तरम् गतगम्यान्तरं भवति एतद् अन्तरं भवति अष्टादश नवदश अनयोः ज्यामानयोः अन्तरं तदा यद् शेषं लब्धं तस्मिन् शेषे ज्या का तद् ज्ञातव्यम् अत्र पश्यन्तु पञ्चविंशत्याधिक द्विशतम् इत्यस्य चापस्य ज्यामानं भवति 79 कलातुल्यम् यतोहि अनयोः मध्ये एकचापस्य अन्तरं 225 चापस्य अन्तरं भवति अनयोः मध्ये यतोहि प्रत्येकचापस्य मानं तु 25 कलात्मकम् अतः 25 चापस्य ज्यामानं भवति 79 कलात्मकम् तदा एकचापस्य मानं किम् एक कलाचापस्य मानं किम् ज्यामानं किम् तदा तद्मानं भवति 79 डिवाइडेड बाय 225 तदा 50 एकशतम् इत्यस्मिन् माने कलात्मक माने चापस्य ज्यामानं किम् अत्र 25तः विभज्यते सेवेंटी नाइन टू जा तर्हि एतावत् मानमस्ति अत्र पश्यन्तु 25 इत्यस्मिन् चापस्य ज्यामानं भवति 79 कला
एक कला चापस्य जामानम् अस्ति 79 डिवाइडेड बाय 225। एक पंचाशत् कला चापस्य जामानं भवति तदराशिगुणपातः भवति गतगम्यांतर गुणा शेषम डिवाइडेड बाय चापमानं तदा एतद्मानम् अत्र प्राप्तम्। अत्र विभागः दीयते। षष्टिभिः गुण्यते एतद् भवति कलात्मकमानम्। एतद् भवति विकलात्मकमानम्। 52 कला 40 विकला अर्थात अस्मिन् पञ्चाशताधिक एकशतम् इत्यस्य चापस्य ज्यामानं किम्? भवति 50 कला 40 विकला। 18तमी चापस्य ज्यामानं किम्? पूर्वमेव अस्माभिः स्वीकृतमेव। सप्तसप्तत्याधिक एकत्रिंशत् शतं कलामितम्। तदा 50 एकशतं कलात्मकं चापस्य ज्यामानं भवति 50 कला 40 विकला। एतद्मानं किमस्ति? यतोहि भुजकला यद् आसीत् भुजकला अस्माकं पार्श्वे एतद् वर्तते 200 अधिक 14 कलामितं भुजकलामानम्। एतस्मिन् भुजकलामाने ज्या किमस्ति? 29 अधिक द्वित्रिंशत् शतं कलामितं मानात् 40 विकला अधिकमानम् अस्ति। अतः एतद् मानम् अस्ति ज्यायाः मानं। चापस्य मानम् अस्ति। चापस्याधारेण ज्यामानं चापः भवति अभीष्ट चापस्याधारेण अभीष्ट ज्यायाः मानम् अभीष्ट ज्यामानम् एतद् सूत्रम् अस्ति। अर्थात् एतावत् चापात्मके माने ज्या किं स्यात् तदा ज्यामानम् अस्ति। अत्र पश्यन्तु द्विशतं कला अधिक 14 कलात्मक द्विशतं कला अधिक 14 कलात्मक चापे
ज्यामानं किं स्यात् एतस्य ज्यामानं प्राप्तम्। एतस्य साधनाय उपक्रमः कः प्रचलति? सर्वादौ सर्वादौ केन्द्रं ज्ञायते। केन्द्रं कथम्? उच्चात् मध्यम ग्रह विशोधनेन यद प्राप्तम् एतावतन्तरं भवति। एतदन्तरम् अस्ति केन्द्रम्। प्रथम पादे केन्द्रमेव भुजांशः गतांशः। एतदेव अस्ति अत्र गतांशः। एतदेव अस्ति भुजांशः। प्रथमे पादे केवल एतदेव भवति केन्द्रांशः। अतः भुजांशानां ज्या एतद् भवति भुजज्या। भुजज्या एतद् भवति भुजज्या। एतद् मानम् अस्ति भुजज्यायाः मानम्। तदा प्रथमे पादे यदि ग्रहः स्यात्, मध्यम ग्रहः स्यात्, तदा गतांशः एव भुजांशः, केन्द्रमेव गतांशाः, गतांशः एव भुजांशः, भुजांशानां या भुजज्या। परन्तु द्वितीय पादे तथा नास्ति। अत्र अतः गतांशः यत्र प्राप्ताः ते केन्द्रांशः प्राप्ताः। केन्द्रांशः भवन्ति राशिद्वयं दशकला। एतस्य अंशाः क्रियन्ते, अंशान् विकलात्मक क्रियते। अत्र विकलात्मक भुजकलामानम् अत्र प्राप्तम्। एतावत् भुजकलामाने ज्याका। एतावत् भुजकलामाने ज्याका। भुजकलायां भुजकला माने ज्या का तस्य आनयनम् अत्र क्रियते। भुजकलायां पंचविंशत्याधिक 200 विभागः दीयते। तदा गतचापः आयाति। यदा गतचापः आयाति गतचापस्य मानम् अत्र नीयते। ज्यात् मानम्। एवमेव अग्रिम चापस्य नाम अत्र अग्रिम गतचापः 18 अस्ति। अतः 18तमी चापस्य जामानम् अत्र स्वीकृतम्। गम्य चापस्य जामानम् अत्र स्वीकृतम्। गतगम्यान्तरम् अत्र क्रियतम्। गतचापः 18तमी, गम्य चापः भवति 19तमी। 19तमी चापस्य चाप नाम 18तमी चापस्य जामानं विशोध्यते। अत्र अन्तरं भवति गतगम्यान्तरम्। गतगम्यान्तरं नाम 19तमी चापस्य 18तमी चापस्य अन्तरम् अत्र एतावत् अस्ति। एतद् अन्तरं न्यूनम् अधिकं च भवितुमर्हति। यथा चापमानं यदि द्वितीय तृतीय चापयोः अन्तरं क्रियते चेत् तदा मानम् अधिकम्। उत्तर अस्मिन् माने ह्रासः भवति। यद् मानं 79 भवति एतद् मानम् इतोपि न्यूनं भवितुमर्हति। यदि चापः ततः अधिकम् अस्ति, चापः अधिकम् अस्ति, तदा माने ह्रासः, उत्तरोत्तर ह्रासः। अत्र 25+200 चापे ज्यामानं भवति एतावत्। एक कला चापे ज्यामानम् अनुपातः 15+100 कलात्मक चापमाने ज्यामानं भवति अनुपातः। एतद् मानमत्र अस्माभिः प्राप्तं। 250 कला अधिक कला 250 कला 40 विकला। एतद् मानं 50+100 चापात्मके माने एतावत् ज्यामानं। तदा 18तमी चापस्य मानं तस्मिन् माने एतस्य मानं योजनेन यद् मानं भवति तद् मानं भवति 29+200 कलामितं। ततः 40 विकला अधिकं मानम् अस्ति 200+400 कलात्मक चापे। अनेनैव प्रकारेण अभीष्टचापः, अत्र अभीष्टचापः अस्माभिः कल्पितः। अभीष्टचापे अभीष्टज्यामानं कथं ज्ञायते तस्य समाधानम् अत्र प्रस्तावितम्। अत्र श्लोके यद् लिखितं तस्य समाधानं पश्यन्तु एकवारं। लिप्ता तत्त्वयमयी भक्ताः। लिप्तकरणं क्रियते। तत्त्व नाम
पंचविंशति तत्वानि भवन्ति। यम शब्देन अंकद्वयम् पंचविंशत्यादिद्विशतम् इत्यनेन विभागः दीयते। यथा अत्र अस्माभिः कृतः एतस्य विभागः एव अत्र अस्माभिः प्रदत्तः। अत्र पश्यन्तु, अत्र एतस्य एव विभागः अत्र मया प्रदत्तः। लिप्तकृतं लिप्तीकरणं क्रियते, लिप्तीकरणं कृत्वा तत्त्वयमयी भक्ता क्रियते। तदा लब्धं ज्या पिंडम गतम, लब्धं ज्या पिंडम आयाति, चापः आयाति, तदा किं क्रियते? गतगम्यान्तराभ्यस्तं गतगम्यान्तरं क्रियते। गतगम्य अनयोः अन्तरमत्र कृतं, गतगम्यान्तरं कृतम्। अभ्यस्तम नाम गुणा क्रियते। केन? यद शेषम लभ्यते तस्मिन् शेषे गुणा क्रियते। विभज्ये तत्त्वलोचनै, तत्त्व नाम पंचविंशति, लोचन नाम नेत्रद्वयम्। अनेन विभज्यते, तदा अत्र विभज्यते। अत्र तदाशकनुपातः उक्तः। तद अवाप्त फलम भवति 250 अधिक कला 40 विकला। एतदमानम् अवाप्त फलम अस्ति। योज्यम ज्या पिंडे गत संज्ञके, गत संज्ञक अस्ति 18तमी चापः। 18तमी चापः मानम् अस्ति। तस्मिन् माने अवाप्त फलम योज्यते। स्यात् कर्मज्या विधि, स्यात् कर्मज्यायाः मानम् एतदस्ति। यदि उत्कर्मज्या अस्ति चेत् तदा तस्य विरुद्धम् उत्कर्मज्यायाः आधारेण ततः विपरीतं क्रियते। अनेनैव प्रकारेण कर्मज्यायाः आधारेण एतस्य ज्ञानं भवितुम् अर्हति। भो मित्राणि, एतस्य आधारेण, एतस्य सूत्रस्य आधारेण अभीष्टज्यायाः माने कथं चापस्य मानं, कथम अभीष्ट चापस्य माने अभीष्टज्यायाः मानम् अस्माभिः प्राप्यते। तस्य समाधानम् अत्र श्लोक मध्ये अनयोः श्लोकयोः सारभूतम् अस्ति। अत्रैव विलम्ब्यते। ओम सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। नमो नमः। श्वः मिलामः। रिकॉर्डिंग बंद करिए दीपुतम जी।